நமஸ்காரம் ஸ்ரீஹரே நமக ஹரே ராம ஹரே ராம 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 ஹரே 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 கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே ஹரே இப்பொழுது ஸ்ரீமத் பாகவதத்தை அடிப்படையாக கொண்ட ஸ்ரீமத் நாராயணியத்தில் எழுபத்தி ஐந்தாவது ஸ்லோக தசகத்தின் ஸ்லோகங்களை முதலில் மெதுவாக சொல்கிறேன் பின்பு சிறிது வேகமாக சொல்கிறேன் நீங்கள் வீட்டில் இருந்தபடியே பார்த்து பாராயணம் செய்து கொள்ளவும் मुदल् श्लोकम् प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्च नन्दगोपेऽपिहर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुर्वेषो रङ्गद्वारं गतो भू குபித குவலையா பீட நாகாவலீடம் இப்பொழுது இரண்டாவது தடவை பிராத்தோஜ கஷிதிபதி வச்சா பிரஸ்துதே மல்ல தூரியே சங்கே ராஜாம் ச மஞ்சா भिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलघ सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीड गावलीढम् इरवद् श्लोकम् पापिष्ठा पेहि मार्गाद धृतमिति वाचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदात् अधिकजवजुषा हस्तिनादृक्ष्यमाणः केलीमुक्तोथ गोपी कुचकलशचिरः स्पर्धिनं कुम्भमस्य व्याहत्याली रणभुवि पुनः निर्गतो वल्गुगासी इरण्डादरमी पापिष्ठा पेहि मार्गाद् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धे अम्बष्ठस्य प्रणोदात् अधिकजवजुषा हस्तिनागृह्यमाण केलीमुक्तोथ गोपी कुचकलशचिरः स्पर्धिनं कुम्भमस्य व्याहत्याली यथास्त्वं चरणभुवि पुनः निर्गदो वल्गुगासी इपोर्दे 3வது ஸ்லோகம் ஹஸ்தப்ரப்யோபயகம் யோ ఝடிதி முனி ஜனஹ யேவதாவன் గజేంద్రం క్రీడన్నపత్య భూమౌ पुनरभिपततः तस्य दन्तं सजीवम् मूलादुन् मूल्यतन् मूलगमहितमः मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभे ललितविरचितम् राधिकायै दिशेति इदा mm -hmm. हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनः एव धावन् गजेन्द्रम् क्रीडन्नापत्यभूमौ पुनरभिपततः तस्य दन्तं सजीवम् मूलादुन् मूल्यतन् मूलगमहितमघा मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभे ललितविरचितम् धिकायै दिशेति इद न श्लोकं दन्तमं से युतमथ हलिना रङ्गमङ्गाभिषन्तं त्वामङ्गल्याङ्गभङ्गे प्रभसहृतमनो लोचना वीक्ष्य लोका हम्भो धन्यो नु नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणा स्त्रिजगति वयमेवेति सर्वे शंसुहू इदव गृह्णानं दन्तमंसे युतमथ हलिना रङ्गमङ्गाभिषन्तं त्वा मङ्गल्याङ्गभङ्गीरभसहृतमनो लोचना वेक्ष्य लोका हंहो धन्यो नो नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्ये क्षणा वयमे वयमेवेति सर्वे शशंसु इपुल् ऐन्दु श्लोकम् पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलासि न खलु बहुजनैः तावदा वेदितो भू दृष्ट्वा थत्वां तदेदं प्रथममुपगते पुण्यकाले जनौघ पूर्णानन्दाविपा सरसमभिजगुः त्वत्कृतानि स्मृतानि इद इरव पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलासि न खलु बहुजनै तावदा वेदितो भू दृष्ट्वा थत्वां तदेदं प्रथममुपगते पुण्यकाले जनौघा पूर्णानन्दाभिपा सरसमभिजगो त्वत्कृतानि स्मृतानि इद आरवद् श्लोकम्. चानूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिभेदे झटिति मिथो मुष्टिपातातिरोक्षम् उत्पातापातनाकर्षनभिविधरणान् यासतां तत्र चित्रम् मृत्योः प्रागेव मल्ल, प्रभुरगमदयं भूरिशो बन्धमोक्षान् इडाद च मल्लीरस्तदनुपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटिति मिथो मुष्टिपातातिरुक्षम् उत्पाता पातनाकर्षणविविधरणान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्ल प्रभुरगमदयम् भूरिशो बन्धमोक्षान इपोल्द 7వది శ్లోకం హాది కష్టం కుమారౌ సులలితవపుషౌ మల్లవీరౌ కఠోరౌ నద్రక్షామో బజమహ త్వరితమితిజనేం भाषमाणे तदानीं चानूरं तं करोद्ब्राह्मणविगलदसुं पोथयामासिथोर्व्या पिष्टो भोन्मुष्टिकोऽपि द्रुतमथहलिना नष्टशिष्टैर्दधावे इपुः इरण्डावनवी हादि कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ नद्रक्षामो व्रजामह त्वरितमिति जने भाषमाणे तदानी चाणोरं तं करोत् ्राह्मणविगलदसुं पोथयामासितो पिष्टो भूर्मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्दधावे इटाव श्लोकम् कं स खलमतिरविदन् कार्यमार्यान् पितृं आहन्तुं व्याप्तमूर्ते तव च समशिषद् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभि

खलमतिरविदन् कार्यमार्यान् पितृं स्तान् आहन्तुं व्याप्तमूर्ते तव च समशिषद् दूरमुत्सारणाय दृष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमुञ्चन्नुदञ्चत् खड्ग्यावल्गदुः सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् इन्बाव श्लोकम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिं आपात्य तो तस्योपरिष्टात् त्वय्यापाते तदैव त्वदुपरिपतिता नाकीनां पुष्पवृष्टिः किं किं ब्रूमस्तदानी सततमपि भिया त्वद्गतात्मा सपेजे सायुज्यं त्वद्वधोथ परमपरमियम् वासनाकालनेमे सद्यो निष्पिष्टसन्धिं भुवि नरपतिं आपा आपात्य तस्योपरिष्टात् त्वय्यापात्येतदैव परिपतिता नाकीनां पुष्पवृष्टि किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायोज्यं त्वद्वधोथ परमपरमि वासनाकालनेमे पतावद् श्लोकं तद्भ्रातॄ नष्टपिष्ट्वा ध्रुतमथपितरो सन्नमनुग्रसेनं कृत्वा राजानमुच्चै यद् कुलमखिलं मोदयन् कामदानै भक्तानामुत्तमं चोद्धवम् अमरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्या पवनपुरपते वृन्धिमे सर्वरोगा इरण्डादवै तद्भ्रातॄ नष्टपिष्ट्वा धृतमथपितरो सन्न सन्नमनोग्रसेनम् कृत्वा राजानमुच्चै यदुकुलमखिलं मोदयन् कामदानै भक्तानामुत्तमं शोद्धवम् अमरगुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धिमे सर्वरोगा ஸ்ரீஹரே நம ஹரே ராம ஹரே ராம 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 ஹரே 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 கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே ஹரே இத்துடன் இந்த தசகம் பூர்த்தி அடைந்தது இனி அடுத்த தசகத்தை அடுத்த வீடியோவில் பார்க்கலாம் லோகா சுகினோ கிருஷ்ணா நாராயண்